శ్రీ శ్రీ సంకష్టము అంటే సమస్య నాశన అంటే తొలగింపు లేదా విద్యం ఈ స్తోత్రం నారవ పురాణంలోనిది సంకటనాశన గణపతి స్తోత్రంతో గణేశుని ఆరాధించడం వల్ల అన్ని సమస్యలు భయాలు తొలగిపోతాయని నారదుడు వివరించాడు ఇందులో గణేషుణ్ణి పన్నెండు పేర్లతో ప్రార్థించడం జరుగుతుంది భక్తితో సంకష్టనాశన గణేషుని స్తోత్రాన్ని జపించండి అన్ని శుభాలు కలుగుతాయి नारदभुवाच प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं वासं स्मरेन्नित्यम् आयुष्कामार्थसि प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टकम् नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसन्ध्यम् ये नरः न च विघ्नभयम् तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्याम् धनार्थी लभते धनम् पुत्रार्थी लभते पुत्राम् मोक्षार्थी लभते कतिम् जपे गणपति स्तोत्रम् फलम् लभेत् संवत्सरेण च लभते नात्र संशयः असभव्य ब्राह्मणेभ्यय च लिखितित्वा यः तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः श्रीनानदपुराणे सङ्कटनाशनगणेशतोत्रमं सम्पूर्णमं ॐ गं गणपतये नमः ॐ श्रीगुरुभ्यो नमः